ओंकारोबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं तृतीय स्कंध 31 मनुष्य जन्म पाइथिवा जीवर गति वर्णना। श्री भगवान उवाच कर्मणा दैव नेत्रेण जन्तुर्देहोपपत्तये स्त्रिया प्रविष्ट उदरं पुंसोरेत कोणाश्रयः कललं त्वेकरात्रेण पंचरात्रेण बुद्बुदं दशाहेन तु कर्कन्धु पेशण्ड्यं वा ततः परम् मासेन तु शिरोजाभ्यां बाहुभ्यां जङ्घविग्रह नख लोम स्त्रीचर्माणि लिङ्गछिद्रो भवस्त्रिभिः चतुर्भिः धातव सप्त पञ्चभिः क्षुत्रुर्भव षड्भिः जरायुणाभितः कुख्यौ भ्राम्यति दक्षिणे मातुर्जघ्राणपानाद्यैर्येधत्ता तुलसंवते शेते मिणिमुत्रयोर्गर्ते स जन्तुर्जन्तुसंभवे कृमिभिः क्षतसर्वाङ्ग सौकुमार्जत् प्रतिक्षणं मूर्च्छा मां प्नोत्तुरो क्लेशस्तस्रत्यैः चिदुतैर्मुहुः कटुतीक्ष्णो श्रलवण रुक्षाम्लादिभिर्लवणैः मातृभुक्तैरुपस्पृष्ट सर्वाङ्गोचितवेदना उल्बेन संवृतस्वस्तिन् तन्त्रैश्च बहिरावृत आस्ते कृत्वा शिरः कुख्यौ भुग्नपृष्ठ शिरोधरा अकल्पस्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्ध स्मृतिर्दैवात् कर्मसन्म शतोद्भवम् स्मरन् दीर्घम् अनुच्छ्वासं सर्व किं नाम विन्दते आरभ्य सप्तमान्मासात्
लब्धबोधपि वेपित नैकत्रास्ते श्रुतिवातैर्विष्ठा भूरि वसोदरः नाथमान ऋषिर्भीत सप्तभद्रि कृताञ्जलि स्तुभित तं विक्लवया वाचा जेनोदरे अर्पितः अन्तुरुवाच तस्योपसन्नं भवितुं जगदिच्छयात् नानातनुर्भुवि बलचरणारविन्दं सोऽहं व्रजामि शरणं यकुतो भयं मे जेनेदृशी गतिर्दस्यतो शतनूरूपा यस्तत्र बद्धैव कर्मभिरावृतात्मा भूतेन्द्रियासम् अयमविलम्ब्य मायाम् आस्ते विशुद्धम् अविकारम् अखण्डबोधम् आतप्यमान हृदये अवसीतं नमामि यः पञ्चभूतरचिते रहितः शरीरे छन्नो जतेन्द्रियगुणार्थचिदात्मकोऽहं तेन विकुण्ठमहिमानं ऋषिं तमेनं वन्दे परं प्रकृतिपुरुषयोः पुमांसं जन्मायो यो रुग्णकर्म निबन्धनेऽस्मिन् सांसारिके पथि चरमस्तभिश्रमेण नष्टस्मृतिः पुनरयं प्रब्रूणितं लोकं जुक्त्या कया महत् अनुग्रहमन्त्रेण ज्ञानं जदेत दधात्तमसः सदैव स्त्रैकालिकं स्थिरचरेष्वनुवर्तितं सः स्तं जीवकर्म पदवीमनुवर्तमाना तापत्रयोपशमनाय वयं भजेम देहन्यदेहविवरे जठराग्निनाश्रु विण्मुत्रकूपपतितो भ्रशतदेह इच्छन्नितो विवसतुं गणयन् समासान् निर्वास्यते कृपणधीर्भगवन् कदानु जेनेदृशीं गतिमसौ दशमाश्चैष सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव दृश्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं धिषणया ननु सप्तभद्रिः शारीरकेदमशरीरपरः स्वदेहे जस्पृष्टया सन्तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रथितं सोऽहं वसनपि विभो बहुदुःखवासं गर्भान् निर्जिगमिषे बहिरन्धकूपे यत्रोपजातमुपसर्पति देवमाया मिथ्यामतिर्जदनु संस्कृतिचक्रमेतत् तस्मादहं विगतवैक्लवविद्ध उद्धरिष्य आत्मानमासु तमस सुहृदात्मनैव भूयो यथा व्यसनम् एतदनेकरन्ध्रं मामे भविष्यतु उपासित तद्विष्णुपादः कपिल उवाच एवं कृतमतिर्गर्भे दशमस्य स्तुवन् ऋषि सद्यः क्षिपत्यवाचिनं प्रसूतैस्तुतिमारुतः तेनावसृष्टसहसा कृत्वा वाक्शिरातुर विनिष्क्रामति कृष्णेन निरुत्साहो हतस्मृतिः पतितो भुव्यसमुद्रे दिष्टा भूरिव चेष्टते पुरोरुयति गते ज्ञाने विपरीतां गतिं गतः परछन्दं न विदुषा पुष्यमाणो जनेन स अनभिप्रेतमापन्न प्रत्याख्यातु मुनीश्वरः सायुतो श्रुतिपर्यङ्के जन्तुस्वेदजसुदृश्यते नेशः कण्डूयलिङ्गानाम् असनोत्थानचेष्टने तुजन्त्यां मत्तचन्दंसा मशकामत्कृणादय रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धापीप्सितो ज्ञानात् दिग्धमन्योऽसुचार्पितः सह देहेन मानेन
वर्धमानेन मन्युना करोति विग्रहं कामी कामीष्वन्तायतात्मनः भूतैः पञ्चभिरारब्धे देहे देहबुधो स्वकृत् अहम् अमेत्य सद्ग्राह करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो जातिसंस्कृतिं योनुजाति ददत्क्लेशम् अविद्या कर्मबन्धनः यद्य सद्भिः पथि पुनः शिष्णोदरकृतोद्यमे आस्थितो रमते जन्तुं तमोविशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिः श्रीर्जसः क्षमा समोदमो भगश्चेति यत्सङ्गात् जातिसंख्यम् त्वेषु शान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्यात्सेतेषु जोषित्क्रीडा मृगेषु च न तथास्य भवेन्मोह बन्धश्चान्य प्रसङ्गत जोषित्सङ्गात् यथा पुंसो यथा तत्सङ्गिसङ्गत प्रजापतिः स्वां दुहितरं दृष्ट्वा तद्रुपदर्शितः रोहितभूतां सन्नुधावत् रुक्षरूपी हतत्रपः तत्सृष्टसृष्टेषु पूर्ण खण्डितधी ऋषिं नारायणमृते जोषिन्मह्येहमायया बलं मे पश्य मायया स्त्रीमया जयिनो दिशां जाकरोति पदाक्रान्तान् भुभ्रीजुम्रेण वे केवलम् सङ्गं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्यो मत्सेवया प्रतिलब्धात्मलाभो वदन्ति जानिरय द्वारमस्य जोपजाति शनैर्माया जोषिद्देव विनिर्मिता तामीख्येतात्मनो मृत्युं तृणैः कूपीमिवावृतम् जां मन्यते पतिं मोहान् मन्मायामृषभायतिं स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यगृहप्रदम् तामात्मनो विजानीयात् पत्यपत्यगृहात्मकं दैवोपसादितं मृत्युं मृगयोर्गायनं दता देहेन जीवभूतेन लोकलोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान् जीवो ह्यस्यानुगो देहो भूतेन्द्रियमनोमय तन्निरोधस्य मरणम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्योख्या योग्यता ददा तत्पञ्चत्वम् अहं माना दुत्पत्तिर्द्रव्यदर्शनम् यथात्मो द्रव्यावयव दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टुत्वायोग्यतानयः तस्मान्न कार्यसन्त्रासो न कार्पण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गश्चरेद्यः सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया मायाविरचिते लोके चरन्नस्य कळेवरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने जीवगतिर्नामैकत्रिंशोऽध्यायः। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।